अथ 40 सर्गः। अथ राजा समृद्धार्थः सुग्रीवः प्लवगेश्वरः उवाच नरशार्दूलम् रामम् परबलार्दनम् आगता विनिविष्टाश्च बलिनः कामरूपिणः वानरेन्द्रा महेन्द्रा भाये मद्विषयवासिनः त इमे बहुविक्रान्तैर्बलिभिर्भीमविक्रमैः आगता वानराघोरा दैत्यदानवसन्निभाः ख्यातकर्मापदानाश्च बलवन्तो जितक्लमाः पराक्रमेषु विख्याता व्यवसायेषु चोत्तमाः पृथिव्यम्बुचरा रामनानानगनिवासिनः कोट्योघाश्च इमे प्राप्ता वानरास्तव किङ्कराः निदेशवर्तिनः सर्वे गुरुहिते स्थिताः अभिप्रेतमनुष्ठातुम् तव शक्ष्यन्त्यरिन्दमा त इमे बहुसाहस्रैरणीकैर्भीमविक्रमैः आगता वानराघोरा दैत्यदानवसन्निभाः यन्मन्यसे नरव्याघ्रप्राप्तकालम् तदुच्यताम् त्वत्सैन्यम् त्वद्वशे युक्तमाज्ञापयितुमर्हसि काममेषामिदम् कार्यम् विदितम् मम तत्त्वतः तथापि तु यथा युक्तमाज्ञापयितुमर्हसि तथा ब्रुवाणम् सुग्रीवम् रामो दशरथात्मजः बाहुभ्याम् सम्परिष्वज्य इदम् वचनमब्रवीत् ज्ञायताम् सौम्य वैदेही यदि जीवति वा न वा स च देशो महाप्राज्ञ यस्मिन् वसति रावणः अधिगम्य तु वैदेहीम् निलयम् रावणस्य च प्राप्तकालम् विधास्यामि तस्मिन् काले सह त्वया नाहमस्मिन् प्रभुः कार्ये वानरेन्द्रणलक्ष्मणः त्वमस्य हेतुः कार्यस्य प्रभुश्च प्लवगेश्वर त्वमेवाज्ञापय विभो मम कार्यविनिश्चयम् त्वम् हि जानासि मे कार्यम् मम वीरणसंशयः सुहृद्वितीयो विक्रान्तः प्राज्ञः कालविशेषवित् भवानस्मद्धिते युक्तः सुहृदाप्तोऽर्थवित्तमः एवमुक्तस्तु सुग्रीवो विनतम् नाम यूथपम् अब्रवीद्रामसान्निध्ये लक्ष्मणस्य च धीमतः शैलाभम् मेघनिर्घोषमूर्जितम् प्लवगेश्वरम् सोमसूर्यनिभैः सार्धम् वानरैर्वानरोत्तमा देशकालनयैर्युक्तो विज्ञः कार्यविनिश्चये वृतः शतसहस्रेण वानराणाम् तरस्विनाम् अधिगच्छदिशम् पूर्वाम् सशैलवनकाननाम् तत्र सीताम् च वैदेहीम् निलयम् रावणस्य च मार्गध्वम् गिरिदुर्गेषु वनेषु च नदीषु च नदीम् भागीरथीम् रम्याम् सरयूम् कौशिकीम् तथा कालिन्दीम् यमुनाम् रम्याम् यामुनम् च महागिरिम् सरस्वतीम् च सिन्धुम् च शोणम् मणिनिबोधकम् महीम् कालमहीम् चापि शैलकाननशोभिताम् ब्रह्ममालान् विदेहांश्च मालवान् काशिकोसलान् मागधांश्च महाग्रामान् पुण्ड्रांस्त्वङ्गांस्तथैव च भूमिम् च कोशकाराणाम् भूमिम् च रजताकराम् सर्वम् च तद्विचेतव्यम् मार्गयद्भिस्ततस्ततः रामस्य दयिताम् भार्याम् सीताम् दशरथः स्नुषाम् समुद्रमवगाढांश्च पर्वतान् पत्तनानि च मन्दरस्य च ये कोटिम् संश्रिताः केचिदालयाः कर्णप्रावरणाश्चैव तथा चाप्योष्ठकर्णकाः घोरलोहमुखाश्चैव जवनाश्चैकपादकाः अक्षया बलवन्तश्च तथैव पुरुषादकाः किरातास्तीक्ष्णचूडाश्च हेमाभाः प्रियदर्शनाः आमनीनाशनाश्चापि किराता द्वीपवासिनः अन्तर्जलचरा घोरा नरव्याघ्रा इति स्मृताः एतेषामाश्रयाः सर्वे विचेयाः काननौकसः गिरिभिर्ये च गम्यन्ते प्लवनेन प्लवेन च यत्नवन्तो यवद्वीपम् सप्तराजोपशोभितम् सुवर्णरूप्यकद्वीपम् सुवर्णाकरमण्डितम्
यवद्वीपमतिक्रम्य शिशिरो नाम पर्वतः दिवम् स्पृशति शृङ्गेण देवदानवसेवितः एतेषाम् गिरिदुर्गेषु प्रपातेषु वनेषु च मार्गध्वंसहिताः सर्वे रामपत्नीम् यशस्विनीम् ततो रक्तजलम् प्राप्य शोणाख्यम् शीघ्रवाहिनम् गत्वा पारम् समुद्रस्य सिद्धचारणसेवितम् तस्य तीर्थेषु रम्येषु विचित्रेषु वनेषु च रावणः सह वैदेह्या मार्गितव्यस्ततस्ततः पर्वतप्रभवा नद्यः सुभीमबहुनिष्कुटाः मार्गितव्यादरीमन्तः पर्वताश्च वनानि च ततः समुद्रद्वीपांश्च सुभीमान् द्रष्टुमर्हथ ऊर्मिमन्तम् महारौद्रम् क्रोशन्तमनिलोद्धतम् तत्रासुरा महाकायाश्छायाम् गृह्णन्ति नित्यशः ब्रह्मणा समनुज्ञाता दीर्घकालम् बुभुक्षिताः तम् कालमेघप्रतिमम् महोरगनिषेवितम् अभिगम्य महानादम् तीर्थेनैव महोदधिम् ततो रक्तजलम् भीमम् लोहितम् नाम सागरम् गत्वा प्रेक्ष्यथ ताम् चैव बृहतीम् कूटशाल्मलीम् गृहम् च वैनतेयस्य नानारत्नविभूषितम् तत्र कैलाससङ्काशम् विहितम् विश्वकर्मणा तत्र शैलनिभा भीमा मन्देहा नाम राक्षसाः शैलशृङ्गेषु लम्बन्ते नानारूपा भयावहाः ते पतन्ति जले नित्यम् सूर्यस्योदयनम् प्रति अभितप्ता स्म सूर्येण लम्बन्ते स्म पुनः पुनः निहता ब्रह्मतेजोभिरहन्यहनि राक्षसाः ततः पाण्डुरमेघाभम् क्षीरोदम् नाम सागरम् गत्वा द्रक्ष्यथ दुर्धर्षा मुक्ताहारमिवोर्मिभिः तस्य मध्ये महान् श्वेतो ऋषभो नाम पर्वतः दिव्यगन्धैः कुसुमितैराचितैश्च नगैर्वृतः सरश्च राजतैः पद्मैर्ज्वलितैर्हेमकेसरैः नाम्ना सुदर्शनम् नाम राजहंसैः समाकुलम् विबुधाः शारणायक्षाः किन्नराश्चाप्सरोगणाः हृष्टाः समधिगच्छन्ति नलिनीम् ताम् निरंसवः क्षीरोदम् समतिक्रम्य तदा द्रक्ष्यथ वानराः जलोदम् सागरम् शीघ्रम् सर्वभूतभयावहम् तत्र तत्कोपजम् तेजः कृतम् हयमुखम् महत् अस्याहुस्तन्महावेगमोदनम् सचराचरम् तत्र विक्रोशताम् नादो भूतानाम् सागरौकसा श्रूयते चासमर्थानाम् दृष्ट्वा भूद्बडवामुखम् स्वादूदस्योत्तरे तीरे योजनानि 13 जातरूपशिलो नाम सुमहान् कनकप्रभः तत्र चन्द्रप्रतीकाशम् पन्नगम् धरणीधरम् पद्मपत्रविशालाक्षम् ततो द्रक्ष्यथ वानराः आसीनम् पर्वतस्याग्रे सर्वदेव नमस्कृतम् सहस्रशिरसम् देवमनन्तम् नीलवाससम् त्रिशिराः काञ्चनः केतुस्तालस्तस्य महात्मनः स्थापितः पर्वतस्याग्रे विराजति स वेदिकः पूर्वस्याम् दिशि निर्माणम् कृतम् तत्त्रिदशेश्वरैः ततः परम् हेममयः श्रीमानुदयपर्वतः तस्य कोटिर्दिवम् स्पृष्ट्वा शतयोजनमायता जातरूपमयी दिव्या विराजति स वेदिका सालैस्तालैस्तमालैश्च कर्णिकारैश्च पुष्पितैः जातरूपमयैर्दिव्यैः शोभते सूर्यसन्निभैः तत्र योजनविस्तारमुच्छ्रितम् 10 योजनम् शृङ्गम् सौमनसम् नाम जातरूपमयम् ध्रुवम् तत्र पूर्वम् पदम् कृत्वा पुरा विष्णुस्त्रिविक्रमे द्वितीयम् शिखरे मेरोश्चकार पुरुषोत्तमः उत्तरेण परिक्रम्य जम्बूद्वीपम् दिवाकरः दृश्यो भवति भूयिष्ठम् शिखरम् तन्महोच्छ्रयम् तत्र वैखानसा नाम बालखिल्या महर्षयः प्रकाशमाना दृश्यन्ते सूर्यवर्णास्तपस्विनः अयम् सुदर्शनो द्वीपः पुरो यस्य प्रकाशते तस्मिंस्तेजश्च चक्षुश्च सर्वप्राणभृतामपि
शैलस्य तस्य पृष्ठेषु कन्दरेषु वनेषु च रावणः सह वैदेह्या मार्गितव्यस्ततस्ततः काञ्चनस्य च शैलस्य सूर्यस्य च महात्मनः आविष्टा तेजसा सन्ध्या पूर्वा रक्ता प्रकाशते पूर्वमेतत्कृतम् द्वारम् पृथिव्या भुवनस्य च सूर्यस्योदयनम् चैव पूर्वा ह्येषादिगुच्यते तस्य शैलस्य पृष्ठेषु निर्झरेषु गुहासु च रावणः सह वैदेह्या मार्गितव्यस्ततस्ततः ततः परमगम्या स्याद्दिक्पूर्वा त्रिदशावृता रहिता चन्द्रसूर्याभ्यामदृश्या तमसावृता शैलेषु तेषु सर्वेषु कन्दरेषु नदीषु च ये च नोक्ता मयोद्देशा विचेया तेषु जानकी एतावद्वानरैः शक्यम् गन्तुम् वानरपुङ्गवाः अभास्करममर्यादम् न जानीमस्ततः परम् अभिगम्य तु वैदेहीम् निलयम् रावणस्य च मासे पूर्णे निवर्तध्वमुदयम् प्राप्य पर्वतम् ऊर्ध्वम् मासान्नवस्तव्यम् वसन्वध्यो भवेन्मम सिद्धार्थाः सन्निवर्तध्वमधिगम्य च मैथिलीम् महेन्द्रकान्ताम् वनषण्डमण्डिताम् दिशम् चरित्वा निपुणेन वानराः अवाप्य सीताम् रघुवंशजप्रियाम् ततो निवृत्ताः सुखिनो भविष्यथा इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये किष्किन्धाकाण्डे 40 सर्गः।